दयाकर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पद पंगजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम्पटोज्ञः कथम् चिदंबर महानटम् हृदि विचिन्तये संततम् न चास्मि कुशल स्मृतौ स्मृति पुराण काव्येषु वा कलासु विविधासु वा परिचितोऽस्म्यहम् नैव भोः कथम् मयि भूभुजाम् भवतु हर्षपूरस्वतः चिदंबर महानटम् हृदि विचिन्तये त्वामहम् नटेश सुरपूजितम् तव तु कुञ्चिताङ्घ्रिम् जनाः विचिन्त्य सकलेप्सितम् समुपयन्ति भक्ता न किम् कथम् विषयोन्मुखः शिवकपर्दिनम् सन्ततम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् सदा शिव भवाम् स्मृतः क्षणिकतोऽपि सर्वार्तिः विना समयदेशकालः भाग्यहीनस्त्वयम् त्वदीय परिचिन्तन रहित नष्ट जन्मा सदा चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् त्वमेव जनको मम त्वमसि मे प्रसूरुन्मनाः त्वमेव सुहृदुत्तमः त्वमसि सूनुरादादयः भवन्तमगजाधिप त्रिदश सार्वभौमत्वकम् चिदम्बर महानटम् हृदि विचिन्तये सन्ततम् मृकण्डुतनजम् पुरा शमनपाश सम्पीडितम् यदीय पद पङ्कजम् शरणमेवावापस्वकम् निहत्य यमुनाग्रजम् शितकमत्रिशूलेन तम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् उमासखचिदात्मकम् तव तु दिव्यरूपम् विभो हृदन्तर निविष्टम् अहमपारयन् वीक्षितुम् उधैव विचरन् बहिर्व्यपनयम् सकालम् कदा चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् विमृश्य मयि किल्बिषान् अवधुनोत्ययम् नार्हति प्रकाममतिदुष्टधीः मम पदाब्जयोः संसृजम् इति क्षिपसि चेत् प्रभो कमुपयामि भीतः।